संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने जान लिया कि संख्यावाचक शब्दों का भी लिंग भेद होता है। पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग में उनका अलग ही रूप बनते हैं। एक शब्द तथा द्विशब्द के रूपों के बारे में हमने जानकारी प्राप्त किया है। इस पाठ में हम उसका अभ्यास करके आगे चलेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं संख्यासु लिंगभेदः इति विषये ज्ञातवन्तः। एकं द्वे इत्यनयोः विशेष अभ्यासमपि कृतवन्तः। इदानीम् अहं ग्रामः इत्यादि शब्दान् वदामि। भवन्तः एकम्, एकः, एका इत्येतेषु उचितं शब्दं योजयित्वा पुनः वदन्तु। यथा ग्रामः, एकः ग्रामः, पुस्तकं, ग्रन्थालयः, पाठः, शाटिका, बालिका, घंटा, विद्यालयः, घटः, राज्यं, प्रदेशः, पुरुषः, विद्यार्थी, घटी, वस्त्रकटः, कथा, मृतवचनं, सुभाषितं, विद्यार्थिनी। श्रीमन्, अहम् अस्वस्थः अस्मि, अतः बहिर्गन्तुम् इच्छामि। कृपया अनुमतिं ददातु। एकः अस्वस्थः अस्ति, सः एकः गन्तुम् इच्छति। अस्तु, गच्छतु। अस्तु, धन्यवादः। कति छात्राः गच्छन्ति? एकः छात्रः गच्छति। पूर्वतनपाठे द्विशब्दस्य स्थाने द्वयमिति उपयुज्य सौलभ्यं सम्पादितवन्तः, अभ्यासमपि कृतवन्तः। यथा मम गृहे बालकद्वयम् अस्ति, मार्गे वाहनद्वयं गच्छति। एवमेव अन्यानि वाक्यानि वदन्ति वा? मम पितुः समीपे घटीद्वयम् अस्ति। मम नेत्रद्वयम् अस्ति। अहं शाटिकाद्वयं क्रीणामि। उत्तमम्। मम गृहे मार्जालद्वयम् अस्ति। उत्तमम्। मम पुत्रद्वयम् अस्ति। उत्तमम्। मम गृहे धेनुद्वयम् अस्ति। मम गृहे पुस्तकद्वयम् अस्ति। मम गृहे कपोतद्वयम् अस्ति। मम समीपे युतकद्वयम् अस्ति। अहं चलच्चित्रद्वयं दृष्टवान्। मम गृहे व्यजनद्वयम् अस्ति। मम गृहे आसन्दद्वयम् अस्ति। मम समीपे लेखनीद्वयम् अस्ति। अहम् अनुजद्वयम् इच्छामि। अहं कॉफीद्वयम् इच्छामि। अहं ह्यः कथाद्वयं पठितवान्। अहं प्रशस्तिद्वयं स्वीकृतवान्। मम गृहे यानद्वयम् अस्ति। उत्तमम्। एतानि कानि? तानि पुष्पाणि। एकं, द्वे, त्रीणि। त्रीणि पुष्पाणि सन्ति। कति पुष्पाणि सन्ति? त्रीणि पुष्पाणि सन्ति। पत्राणि। कति पत्राणि सन्ति? त्रीणि पत्राणि सन्ति। फलानि। कति फलानि सन्ति? त्रीणि फलानि सन्ति। एते के? ते चमसाः। त्रयः चमसाः सन्ति। त्रयः चमसाः सन्ति। कति चमसाः सन्ति? त्रयः चमसाः सन्ति। सुधाखण्डाः। कति सुधाखण्डाः सन्ति? त्रयः
सुधाखण्डाः सन्ति पुरुषाः कति पुरुषाः सन्ति त्रयः पुरुषाः सन्ति सैनिकाः कति सैनिकाः सन्ति त्रयः सैनिकाः सन्ति पत्रिकाः एताः काः ताः पत्रिकाः एकं द्वे त्रीणि तिस्रः पत्रिकाः सन्ति तिस्रः पत्रिकाः सन्ति कति पत्रिकाः सन्ति तिस्रः पत्रिकाः सन्ति एताः सञ्चिकाः एताः काः ताः सञ्चिकाः एकं द्वे त्रीणि तिस्रः सञ्चिकाः सन्ति कति सञ्चिकाः सन्ति तिस्रः सञ्चिकाः सन्ति कपाटिकाः कति कपाटिकाः सन्ति तिस्रः कपाटिकाः सन्ति कूप्यः कूप्यः कति कूप्यः सन्ति तिस्रः कूप्यः सन्ति घट्यः कति घट्यः सन्ति तिस्रः घट्यः सन्ति कति लेखन्यः सन्ति तिस्रः लेखन्यः सन्ति इदानीम् अहं वदामि भवन्तः अनुवदन्तु त्रीणि त्रयः तिस्रः त्रीणि वदन्तु त्रयः तिस्रः इदानीम् अहं शब्दान् वदामि भवन्तः उचितान् शब्दान् योजयन्ति तत् उदाहरणार्थं बालकाः त्रयः बालकाः बालिकाः पुरुषाः सुधाखण्डाः गृहाणि वातायनानि वस्त्रकटाः युवकाः मार्गाः वाहनानि आसन्दाः लेखन्यः घट्यः मस्तकानि शाटिकाः कूप्यः आच्छादकानि इदानीम् एतेषाम् उपयोगं कृत्वा वयं वाक्यानि वदामः यथा पेटिकायां तिस्रः सञ्चिकाः सन्ति मम गृहे त्रीणि वाहनानि सन्ति ग्रामे त्रयः देवालयाः सन्ति एवं विविधानि वाक्यानि वदामः वदतु प्रकोष्ठे त्रयः बालकाः सन्ति उत्तमं ग्रामे त्रीणि मन्दिराणि सन्ति वृक्षात् त्रीणि फलानि पतन्ति अहं तिस्रः कथाः जानामि गगने त्रीणि विमानानि सन्ति अहं तिस्रः भाषाः जानामि मम गृहस्य पुरतः त्रयः वनसवृक्षाः सन्ति अहं मासे त्रीणि चलनचित्राणि पश्यामि उत्तमं मार्गे त्रीणि वाहनानि सन्ति उत्तमं त्रयः बालकाः नृत्यं कुर्वन्ति उत्तमं शिवस्य त्रीणि नेत्राणि सन्ति उत्तमं प्रयागे तिस्रः नद्यः सम्मिलन्ति उत्तमं नदीतीरे तिस्रः महिलाः वस्त्रं प्रक्षालयन्ति उत्तमं मम त्रयः अग्रजाः सन्ति दशरथस्य तिस्रः भार्याः सन्ति त्रीणि त्रयः तिस्रः। अब आप जान गए होंगे कि त्रि शब्द का नपुंसकलिंग में त्रीणि, पुल्लिंग में त्रयः और स्त्रीलिंग में तिस्रः इस प्रकार रूप होते हैं। आगे का शब्द जिस लिंग का होता है संख्या शब्द का भी उसी लिंग में प्रयोग करना चाहिए। पर्णं पर्णानि एकं द्वे त्रीणि चत्वारि
कति पर्णानि सन्ति? चत्वारि पर्णानि सन्ति। फेनकं फेनकानि। चत्वारि फेनकानि सन्ति। चत्वारि फेनकानि सन्ति। कति फेनकानि सन्ति? चत्वारि फेनकानि सन्ति। कंकणानि। कति कंकणानि सन्ति? चत्वारि कंकणानि सन्ति। कंदुकानि। कंदुकानि। कति कंदुकानि सन्ति? चत्वारि कंदुकानि सन्ति। भवान् वदतु, कति कंदुकानि सन्ति? चत्वारि कंदुकानि सन्ति। चषकः। चषकाः। एकं द्वे त्रीणि चत्वारि। चत्वारः चषकाः सन्ति। चत्वारः चषकाः सन्ति। कति चषकाः सन्ति? चत्वारः चषकाः सन्ति। भवती वदतु, कति चषकाः सन्ति? चत्वारः चषकाः सन्ति। कति बालकाः सन्ति? चत्वारः बालकाः सन्ति। उत्तमं। भवती वदतु, कति बालकाः सन्ति? चत्वारः बालकाः सन्ति। कति चमसाः सन्ति? चत्वारः चमसाः सन्ति। उत्तमं। भवती वदतु। चत्वारः चमसाः सन्ति। उत्तमं। लेखन्यः। एकं द्वे त्रीणि चत्वारि। चतस्रः लेखन्यः सन्ति। चतस्रः लेखन्यः सन्ति। कति लेखन्यः सन्ति? चतस्रः लेखन्यः सन्ति। चतस्रः लेखन्यः सन्ति। अंकन्यः। एकं द्वे त्रीणि चत्वारि। चतस्रः अंकन्यः सन्ति। चतस्रः अंकन्यः सन्ति। कति अंकन्यः सन्ति? चतस्रः अंकन्यः सन्ति। सञ्चिकाः। सञ्चिकाः। कति सञ्चिकाः सन्ति? चतस्रः सञ्चिकाः सन्ति। कति सञ्चिकाः सन्ति? चतस्रः सञ्चिकाः सन्ति। चतस्रः सञ्चिकाः सन्ति। उत्तमं। पुनः उच्चारयन्तु। चत्वारि। चत्वारि। चत्वारः। चत्वारः। चतस्रः। चतस्रः। चत्वारि। चत्वारि। चत्वारः। चत्वारः। चतस्रः। चतस्रः। चत्वारि। चत्वारि। चत्वारः। चत्वारः। चतस्रः। चतस्रः। इदानीम् एतेषाम् उपयोगं कृत्वा वयं वाक्यानि वदामः। यथा मम गृहस्य पुरतः चत्वारि सस्यानि सन्ति। मम गृहस्य मार्गे चत्वारः देवालयाः सन्ति। मम गृहे चतस्रः कपाटिकाः सन्ति। एवमेव अन्यान्यवाक्यानि वदन्ति वा? वदतु। चत्वारः पुरुषार्थाः सन्ति। उत्तमं। दशरथस्य चत्वारः पुत्राः सन्ति। वदतु। समुद्रे चतस्रः नौकाः गच्छन्ति। चत्वारः वेदाः सन्ति। ब्रह्मदेवस्य चत्वारि मुखानि सन्ति। उत्तमं। मम गृहे चत्वारः जनाः सन्ति। मम गृहे चत्वारि वाहनानि सन्ति। पुनः वदतु। मम गृहे चत्वारि वाहनानि सन्ति। उत्तमम्। अहं चतस्रः रोटिकां खादामि। खादामि। उच्चैः वदतु। उच्चैः वदतु। चतस्रः रोटिकाः खादामि। क्रीडाङ्गणे चत्वारः स्पर्धालवः धावन्ति। उत्तमम्। मम मातुः समीपे चतस्रः कण्ठहाराः सन्ति। कण्ठहाराः। चत्वारः कण्ठहाराः। पुनः वदतु। मम मातुः समीपे चत्वारः कण्ठहाराः सन्ति। उत्तमम्। विद्यालये चत्वारः अध्यापकाः सन्ति। मम गृहे चत्वारः ग्रन्थाः सन्ति। उत्तमम्। मार्गे चत्वारः गजाः सन्ति। देवालयस्य पुरतः चत्वारः भिक्षुकाः सन्ति।
वेदिकायां चतस्रः महिलाः गायन्ति। मम गृहस्य पुरतः 4 गर्ताः सन्ति। भारतदेशे 4 महानगराणि सन्ति। 4 महानगराणि। पुनः वदतु। भारतदेशे 4 महानगराणि सन्ति। मम समीपे 4 पुस्तकानि सन्ति। उत्तमम्। पञ्चानन्तरं संख्यानां लिङ्गभेदः नास्ति। यथा 5 बालकाः गच्छन्ति, 5 बालिकाः पठन्ति, 5 वाहनानि सन्ति। एवमेव 6 बालकाः सन्ति, 6 महिलाः गच्छन्ति, 6 वातायनानि सन्ति। एवं 5 अनन्तरं संख्यानां लिङ्गभेदः नास्ति। 4, 4, चतस्रः। चतुर शब्द का नपुंसकलिंग में 4, पुल्लिंग में 4 और स्त्रीलिंग में चतस्रः इस प्रकार रूप होते हैं। अब आप लोग कई दृश्य देखेंगे जिसमें इनका प्रयोग किया गया है। नमो नमः। नमो नमः। किं भोः कुशली वा? आम्, अहं कुशली। भवान् ह्यः कुत्र गतवान् आसीत्? अहं ह्यः एकं चलनचित्रं द्रष्टुं गतवान् आसम्। ओहो। उत्तमं चलनचित्रं। तत्र नायकद्वयम् आसीत्। किं भोः, एकापि नायिका नासीत् वा? आसीत् भोः, नायिकाद्वयम् आसीत्। नायकद्वयं? नायिकाद्वयम्? आहत्य 4 मुख्यपात्राणि आसन्, सत्यं खलु? सत्यम्। एकः खलनायकः अपि आसीत्। ओहो। तस्य 4 अनुचराः आसन्। 4 अनुचराः? आम्। नायिकायाः एकापि सखी नासीत् वा? आसन् भोः, 4 सख्यः आसन्। परन्तु 3 सख्यः, खलनायकस्य 3 अनुचराः, एवं 6 जनाः मृताः भवन्ति। इत्युक्ते अन्ते 4 पात्राणि अवशिष्टानि, एवं खलु? सत्यं भोः, परन्तु चित्रम् उत्तमं चित्रम्। तर्हि अहं श्वः अवश्यं पश्यामि। अवश्यं पश्यतु। राम राम। राम। भोः मित्र, भवान् रसप्रश्नपुस्तकं पठितवान् वा? आम्, सम्यक् पठितवान्। तर्हि तद्विषये प्रश्नान् पृच्छामि वा? अस्तु, पृच्छतु। अस्तु। कति वेदाः सन्ति? 4 वेदाः सन्ति। अस्तु। शिवस्य कति नेत्राणि सन्ति? शिवस्य 3 नेत्राणि सन्ति। रामस्य कति पुत्राः सन्ति? रामस्य पुत्रद्वयम् अस्ति। 3 गुणाः के? सत्त्व रजस् तमो गुणाः। दशरथस्य कति पत्न्यः सन्ति? दशरथस्य 3 पत्न्यः आसन्। दुर्योधनस्य भगिन्यः काः? दुर्योधनस्य दुश्शला एका एव भगिनी। महिला पर्व नाटके कति नायिकाः सन्ति? महिला पर्व नाटके 4 नायिकाः सन्ति। अस्तु। तर्हि भवता सम्यक् पठितं। साधु साधु। इदानीं वयम् एकं सुभाषितं शृणुमः। यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किम्। लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यति। यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किम्। लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यति। दर्पणः किं करिष्यति। दर्पणः मानवेभ्यः प्रतिबिम्बं प्रदर्श्य अलङ्कारादिविषये बहु उपकारं करोति। परन्तु लोचनाभ्यां विहीनः दर्पणतः लाभं स्वीकर्तुं न शक्नोति। एवमेव लोके शास्त्राणि बहून् उत्तमान् विचारान् बोधयन्ति।
प्रज्ञाहीनः शास्त्रतः लाभं प्राप्तुं न शक्नोति, प्रज्ञावान् शास्त्रतः महान्तं लाभं प्राप्य जीवने सन्तोषम् अनुभवति। यथा अंधः दर्पणतः लाभं स्वीकर्तुं न शक्नोति, तथैव शास्त्रतः प्रज्ञाहीनः लाभं प्राप्तुं न शक्नोति। अतः शास्त्रं सुसूक्ष्मया बुद्धिया पठनीयम्। सुभाषित का अर्थ ये है, जिसकी स्वयं प्रज्ञा नहीं होती है उसका शास्त्र से क्या प्रयोजन। जैसे जो व्यक्ति खुद नहीं देख पाता उसको आईने से क्या प्रयोजन। अहम इदानीम् एकां कथां वदामि, सावधानेन शृण्वन्तु। रोहिदासः कस्यचन चर्मकारस्य पुत्रः। सः गंगानद्याः तीरे वसति स्म। सः चर्मकारस्य पुत्रः इति कारणतः स्वजीवने वृत्तिमपि स्वीकृतवान्, चर्मकारवृत्तिमेव। पादरक्षा निर्माणं करोति, विक्रयणं करोति, स्वजीवनं निर्वहति। परन्तु सः हरिभक्तः, धर्मिष्ठः, तत्कारणतः सर्वदा हरिनाम भजति स्म। पादरक्षा निर्माण समये अपि सः हरिनाम वदति स्म। एतत् कारणतः सः प्रसन्नः, शान्तः आसीत्, सः आनन्दपूर्णः आसीत्। सर्वदा व्यवहार समयेपि सः आनन्दपूर्णः भवति स्म। तत्कारणतः जनाः वदन्ति स्म, एषः आत्मानन्दं प्राप्तवान्, अतः एव सर्वदा आनन्दपूर्णः भवति। तस्य बहवः शिष्याः आसन्। एकः धनिकः धर्मिष्ठः शिष्यः आसीत्। सः चिन्तितवान्, मम गुरुः क्षुद्रं पादरक्षा निर्माणं करोति, एतेन जीवनं करोति, एवं न भवितव्यं। सः जीवने उत्तमवृत्तिम् आश्रयेत्, एतेन जीवनं कुर्यात् इति चिन्तयति। सः एकम् उपायं चिन्तयति। गुरोः समीपम् आगच्छति। गुरो, अहं श्वः तीर्थयात्रां गमिष्यामि। मम समीपे एकः निकषः अस्ति। तं निकषम् अहं भवतः गृहे स्थापयामि। एकमासानन्तरं प्रतिस्वीकरोमि। निकषः विशिष्टः अस्ति। निकषेण सह यदि अन्यः लोहः भवति तर्हि सः लोहः अपि सुवर्णमयः भवति। भवान् एतस्य निकषस्य उपयोगं कर्तुम् अर्हति इति उक्तवान्। रोहिदासः अपि अङ्गीकृतवान्। शिष्यः स्वगृहतः निकषम् आनीय गुरोः गृहे कोणे स्थापितवान्। तीर्थयात्रार्थं शिष्यः गतवान्। एकमासानन्तरं प्रत्यागतवान्। सः चिन्तयति, मम गुरुः इदानीं धनिकः अस्ति, तस्य गृहे यथेष्टं धनमस्ति, तस्य गृहमपि इदानीं भव्यं जातमस्ति, एवं चिन्तयति। सः गुरोः गृहम् आगच्छति, पश्यति, प्राचीनमेव गृहं। गुरुः अपि तथैव अस्ति, तदेव कार्यं कुर्वन् अस्ति। पादरक्षायाः निर्माणं कुर्वन् अस्ति, हरिनाम जपन् अस्ति। शिष्यः गुरोः समीपे आगत्य पृच्छति, गुरो, अहम् एकं निकषं दत्तवान्, सः निकषः कुत्र अस्ति? गुरुः किञ्चिदिव स्मरणं कृतवान् इव चिन्तयित्वा वदति, शिष्य, सः निकषः कुत्र स्यात्? भवान् यत्र स्थापितवान् तत्रैव स्यात्, अन्वेषणं करोतु। एषः शिष्यः स्वयं यत्र स्थापितवान् तत्र गत्वा पश्यति, सः निकषः तत्रैव अस्ति, यथा स्थापितवान् तथैव अस्ति। ततः एव शिष्यः गुरोः मुखं पश्यति। सः गुरुः आनन्दपूर्णः अस्ति, मुखे आनन्दकान्तिः दृश्यते, समग्रगृहम् आनन्दपूर्णमस्ति। तदा गुरुः एव वदति, वत्स, निकषस्य उपयोगेन अहं किं वा करोमि? सुवर्णं कुर्याम्। सुवर्णेन मम कः लाभः? अकस्मात् सुवर्णनिर्मितिः भवति चेदपि, गृहे सुवर्णं धनादिकम् अस्ति चेदपि तस्य रक्षणविषये मया चिन्तनीयं। परन्तु सुवर्णलोभकारणतः तस्य रक्षणादिविषये चिन्तामग्नः भवितुम् अहं न इच्छामि। मम आनन्दपूर्णस्थितितः पतितुम् अहं न इच्छामि।
अतः मम जीवने सुवर्णस्य निकषस्य आवश्यकता एव नास्ति। तदा शिष्यः रोमाञ्चितः भवति। एवं सरलजीवनं करोति चेदेव आनन्दपूर्णः भवति मनुष्यः। तर्हि अहमपि निकषेण उपयोगं न स्वीकरोमि, निकषं गङ्गानद्यां क्षिपामि, ममापि जीवने निकषात् प्रयोजनं मास्तु इति चिन्तयित्वा सः निकषं नद्यां क्षिपति। अनन्तरं गुरोः समीपे वदति, गुरो भवान् ममापि तम् आनन्दं प्राप्तुं कः उपायः इति बोधयतु। अनन्तरं शिष्यः अपि स्वजीवनं कर्मयोगमयं करोति। हरिनाम जपन् सरलां वृत्तिम् आश्रित्य जीवनं करोति, श्रेष्ठः भवति। कथायाः अर्थं ज्ञातवन्तः किल? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ अब ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।